जय श्री बालाजी मित्रों, बालाजी कृपा एस्ट्रो में आपका स्वागत है। मित्रों, आज आप और हम विष्णु सहस्त्र नाम का पाठ कर रहे हैं, जो संस्कृत में पाठ है। भगवान नारायण की सदैव कृपा हेतु माँ भगवती लक्ष्मी राज राजेश्वरी भगवती की कृपा हेतु आज हम विष्णु सहस्त्र नाम का पाठ कर रहे हैं। उम्मीद है कि आप हम सबको पसंद आएगा। इसका नित्य रोज सुनने से, पाठ करने से माँ भगवती लक्ष्मी जी की हमेशा कृपा रहती है, क्योंकि विष्णु सहस्त्र नाम का पाठ जहाँ होता है वहाँ स्वयं नारायण विराजमान रहते हैं, भगवान विष्णु विराजमान रहते हैं। जहाँ विष्णु विराजमान है वहाँ माँ भगवती लक्ष्मी जी हमेशा विराजमान रहते हैं। तो आइए विष्णु सहस्त्र नाम का पाठ हम शुरू करते हैं। ओम श्री परमात्मने नमः। अथ विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुः सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तुतेरर्चे नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहपुश्रीमान् केशवः पुरुषोत्तमः सर्वशिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भरता प्रभुः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्पराक्षो महास्मनः अनादिनिधनो धाता विधाता धातुरोत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभः मरप्रभुः विश्वकर्मा मन्वस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो श्रेष्ठः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वविश्वरेता प्रजाभवः
अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशुरा बभ्रूर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वराराओः महातपाः सर्वगः सर्वविदभानुर्विक्ष्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्टचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघः सुचिदूर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्ये वपुः श्रीमान् मयात्मा महादृध्रीक् महिश्वासो महीभरतः श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः संघाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्त्राविश्रुतात्मा सुरारिः गुरुर्गुरुत्तमाद्धामः सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रगुविवाचस्पतिरुधारथी अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः श्रेष्ठकृत्शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहे वृषभो विष्णोर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बहुद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः हृदः स्पष्टाक्षरो मन्त्रचन्द्रांशून्वहस्करद्युतिः अमृतसोद्भवो भानुः ससबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावरतो नेकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजीदनन्तजीत् इष्टो विशिष्टशिष्टिष्टः शिखण्डी नहुषो वृष क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्राचितः प्राणः प्राणदो वाशवानुजः अपाम्निधिर्धिष्ठानमप्रदत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकः स्तारणस्तारः सूरर्सूरिर्जनेश्वरः अनुकूलः सदावर्तः पद्मे पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरो रोहितो मार्गोर्हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः
उद्भवः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेषणः रामो विरामो विरजो मार्गो न्ययो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययाम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो भूर्धर्मयूखो महानखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञो युज्यमहिज्यश्च क्रतुः सत्रं सता गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुरविदारणः स्वाप्नः स्ववशोऽप्यापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी धर्मगर्भो धनीश्वरः धर्मकुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्राक्षुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुषोत्तमः विनयोजयः सत्यसंघो दासार्हः सात्वतां पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधाश्वाङ्गोजतकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्पराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खड्गपरशुर्दारुणो द्रविणप्रदः देवी श्री सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसाम सामग साम निर्वाणं भेखजं बिख संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शान्तिदः सृष्टा कुमुदः कुमलेशयः गोहितो गोपतिर्गोप्ता वृषभक्षो वृषप्रियः अनिवर्ति निवर्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांवरः श्रीरः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेय श्रीमान् लोकाश्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतच्चक्षुः निशः शाश्वतमस्थिरः भूषयो भूषणो भूतिरविशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो वितमिक्रमः कालनेमि निहावीरः शौरिः शूरजनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्ये वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः
ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरवसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदो श्रेष्ठः श्रीनिवासः सुयामुनः भूतावासो वासुदेवः सर्वासो निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्था पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनेकः सवः कः किं यतत्पदमनोत्तमं लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनागदी वीरः विषमः शून्यो घृतशिरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधसो धन्यः सत्यमेधाधराधरः तेजौ वृषो ज्योतिधरः सर्वशस्त्रभृतांवरः प्रगृहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुश्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवर्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गोलोकशारङ्गः स्वतन्तोस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो पद्मरत्नलाभैशुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित्शत्रुतापनः न्यग्रोधो धुम्भरो श्वत्थः चाणो रान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः मूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुरवृहत्कृशः स्थूलो गुणभिर्निर्गुणो महान् अधृतः स्वधृतः स्वस्य प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमः शरणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोहः प्रियकृत प्रीतिवर्धनः विहाय सगति ज्योतिः स्वरोचिरहुतभुग्विभुः रविर्विलोचनः सूर्यसवितारविलोचनः अनन्तो हुक्भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा महर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कविरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः ऐरौद्रयकुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दशः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तस्थिर्जितमन्योरभयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिदाङ्गदः जननो जन्म जन्मान्धिरभीमो भीमपराक्रमः
आधारः निर्योधाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भुवस्वरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृत यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दन स्रष्टा श्रुतिक्षः पापनाशनः शङ्खनरन्दकी चक्रे सारङ्ग धन्वार गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानामशेषेण प्रकीर्तितम् य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोऽमुद्रे च मानवः वेदान्तज्ञो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात् कामनामवाप्नुयात् कामे प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सोत्थाय शुचिस्तद्मानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगाद्युमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भवान् मुच्यते भीतस्तो मुच्येनापन्न आपदः दुर्गान्येत्यरत्याशुः पुरुषः पुरुषोत्तम स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवन्विधानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शांति शरीर धृति स्मृति कीर्तिभिः न क्रोधो न च मात्स्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्कनक्षत्राखं दिशो भूमिमोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वशयरोगक्षराक्षसम् जगद्वशे वर्तमेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिसत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमनामाचारः प्रथमं परिकल्पते आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जगञ्जागमं चेदं जगन्नारायणोद्भवः योगो ज्ञानं तथा सांख्यं विद्या शिल्पापि कर्म च वेदान्तशास्त्राणि विद्यामेतत् सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः श्रीन्लोकान् व्याप्य भुक्तात्मा भुङ्क्ते विश्वभुक्तव्ययः इदं स्तवं भगवतो विश्वाव्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्नो सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्यकं भजन्ति ये पुष्पराक्षं न ते यान्ति पराभवम् इति विष्णोर्दिव्यनामस्तोत्रम्।